गोपाल सतनाम स्तोत्रम्। ओम गोपालो गोपतिर्गोप्ता गोविंदो गोकुलप्रिया गंभीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानंदनो नंदी नंदीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीत प्रियो नेता नवीन घन सुंदरः नवबालकवालस्यो ललितानंद तत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्य सुखदायकः कदम्ब कुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचन पंकजः कामी कांतकलानंदी कांतः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश समनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशि रासानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेम सागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित। ओम गोपालो गोपतिर्गोप्ता गोविंदो गोकुलप्रिया गंभीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानंदनो नंदी नंदीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीत प्रियो नेता नवीन घन सुंदरः नवबालकवालस्यो ललितानंद तत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्य सुखदायकः कदम्ब कुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचन पंकजः कामी कांतकलानंदी कांतः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश समनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशि रासानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेम सागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित। ओम गोपालो गोपतिर्गोप्ता गोविंदो गोकुलप्रिया गंभीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानंदनो नंदी नंदीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीत प्रियो नेता नवीन घन सुंदरः नवबालकवालस्यो ललितानंद तत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्य सुखदायकः कदम्ब कुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचन पंकजः
कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशिरासानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यः सुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशिरासानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यः सुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः
विश्वेश शमनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुको प्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशिराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुको प्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशिराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुको प्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशिराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता
नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशिरासानन्दकरो रसः राधिकाराधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशिरासानन्दकरो रसः राधिकाराधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौस्नेत् प्रकाशित ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रिया गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकबालस्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः
कृपालो करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेधः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वर सुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखो प्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशिरासानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तौ स्नेत् प्रकाशितः